प्यारे भक्तों, आज बुधवार का दिन विघ्नहर्ता भगवान गणेश जी का दिन माना गया है। आज के दिन भगवान गणेश जी की पूजा अर्चना करने से धन दौलत, सुख समृद्धि, यश वैभव, बुद्धि और विवेक की प्राप्ति होती है। जीवन से सभी कष्ट छू मंतर हो जाते हैं। कहते हैं ना मानो तो करके देखो, जिन्होंने किया है उनके उनके घर देखो। प्यारे भक्तों, भगवान गणेश जी को सभी देवी देवताओं में सबसे अधिक विवेकशील और प्रथम पूजनीय माना गया है। ऐसा माना जाता है कि जो भक्त गौरी पुत्र भगवान गणेश जी की पूजा अर्चना करता है, उसके जीवन में कभी कोई संकट नहीं आता है, उसके सभी मनोरथ पूर्ण होते हैं। प्यारे भक्तों, आज हम आपको भगवान गणेश जी का जो महामंत्र बताने वाले हैं, उसका जो भक्त नियमित रूप से प्रतिदिन 108 बार जाप या श्रवण करता है, उसका जीवन सुखी और निरोगी रहता है। जीवन में कभी भी धन की कमी नहीं होती है। घर में होने वाले क्लेश से मुक्ति मिल जाती है। धंधा व्यापार में अप्रत्याशित वृद्धि होती है। शादी विवाह में आ रही अड़चने दूर होती हैं। प्यारे भक्तों, आइए गजानन महाराज के इस परम शक्तिशाली चमत्कारी महामंत्र को कम से कम 108 बार सुन लेते हैं। लेकिन उससे पहले सभी भक्तों से एक प्यारा सा निवेदन है, वीडियो पसंद आए तो दिल से एक लाइक करिएगा और इसी तरह के कल्याणकारी वीडियो आगे भी देखने के लिए हमारे चैनल मंत्र की विद्या को सब्सक्राइब करके कमेंट में जय गजानन महाराज जरूर लिखें। प्यारे भक्तों, महामंत्र कुछ इस प्रकार है। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः।